मूकपञ्चशती कटाक्षशतकम् श्लोकास् 81 to 90। कामाक्षि केऽपि सुजना स्वदपाङ्कसङ्ख्ये कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोरकुटुम्बपोषाः नत्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलदे कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यन्तचञ्चलमकृत्रिममञ्जनं किं जङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुर किमुहुताशनसङ्कहीनः कामाक्षि नेत्ररुचिनीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ति बीजाय विभ्रममदोदय गूर्णिताय कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणाम् निन्दाङ्कुरो विदलितोत्पलचातुरीणाम् दीपाङ्कुरो भवतमिस्रकदम्बकानाम् कामाक्षि पालयतु माम् त्वदपाङ्गपातः कैवल्य दिव्यमणिरोहण पर्वतेभ्यः कारुण्यनिर्जरपय कृतमज्जनेभ्यः कामाक्षि किङ्करित शङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षण विभ्रमेभ्यः अल्पीय एव नवमुत्पलमम्बहीना मीनस्य वासरणिरम्बुरुहां च किं वा दूरे मृगीदृगसमञ्जसमञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभव बसितपङ्किलशङ्करोरः सीमाङ्गणे किमपि रिङ्खणमाददानः हेलावधूतललित श्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिदाटी चूताटवीषु बुधकोकिललान्यमानम् माध्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षण विलास वसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिन सुलभं प्रवाहम् तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गी कामाक्षि किं तव कटाक्ष महाम्बुवाहः। श्रीमात्रे नमः।